प्रथमः स्वातन्त्र्यसङ्ग्रामः क्रीस्तशकं षोडशशततमं वर्षम् आङ्ग्लदेशस्य इतिहासे उच्छूयस्थितियुक्तः कालखण्डः आसीत्। यद्यपि सः लघुदेशः तथापि महान्तं स्वप्नम् एव पश्यन् आसीत्। तदा आङ्ग्लदेशं राज्ञी द्वितीया एलिजबेत् शास्ति स्म। सुप्रसिद्धः नाटककारः शेक्स्पियर् स्वस्य नाटकानां प्रदर्शनम् आरब्धवान् आसीत्। तस्मिन् एव कलाखण्डे नाविकः सर् वाल्टर् रियाली अमेरिकातः आलुकं तमाखुं च स्वदेशं प्रति आनीतवान्। सर् फ्रान्सिस् बेकन् वर्यः नूतनशैल्या प्रबन्धान् लिखितवान्। एवम् अनेके प्रमुखाः स्वक्षेत्रेषु विशेषतया प्रसिद्धिं गताः। तस्य एव शतकस्य अन्तिमदिनेषु ईस्ट् इण्डिया कम्पनी नाविकायै वाणिज्यसंस्थायै दूरे विद्यमानेषु पूर्वदेशेषु स्ववस्तूनि विक्रेतुम् अनुमतिं यच्छन्ती पत्रे हस्ताङ्कनं कृतवती राज्ञी। तस्याः संस्थायाः प्रतिनिधिः सर् थामस् रो नामकः तदानीन्तन मोगलराज्यस्य जहाङ्गीरस्य आस्थाने 3 वर्षाणि यावत् आसीत्। तस्मिन् महाराजस्य अभिमानः उत्पन्नः। अतः महाराजः भारते वाणिज्यं कर्तुं तस्मै अनुमतिं दत्तवान्। इत्थं सूरत् नामे आरब्धं वाणिज्यं शीघ्रमेव अन्येषु प्रदेशेषु अपि प्रसृतम् अभवत्। कालक्रमशः प्रवृद्धः ईस्ट् इण्डिया संस्थायाः आशा आयात-निर्यातस्य सीमाम् अतिक्रम्य अन्येषां कार्याणाम् आरम्भस्य प्रचोदिका अभूत्। तदानीन्तनः मुगल्महाराजः दुर्बलः आसीत् इति कारणेन लघूनां संस्थानां राजानः अपि प्रबलाः अभवन्। तेषु परस्परं स्पर्धा अपि आरब्धा। एतस्याः परिस्थितेः सम्यक् उपयोगः कृतः ईस्ट् इण्डिया संस्थया। तया अपि अल्पं सैन्यं निर्मितम्। राज्ञोः मध्ये वैरत्वम् उत्पाद्य तयोः एकस्मै सैन्यस्य साहाय्यं दत्त्वा पश्चात् तस्य प्रतिफलरूपेण तस्मात् राज्ञः किञ्चित् भूप्रदेशं प्राप्नोति स्म सा संस्था। एवं शतस्य अर्धकशतस्य वा वर्षाणाम् अभ्यन्तरे अस्य देशस्य राजभ्यः अपि ईस्ट् इण्डिया संस्था बलवती जाता। तस्याः शक्तिः दिने दिने प्रवृद्धा। विविधानि कारणानि उक्त्वा उपायेन बलप्रयोगेण वा सर्वेषां राज्यानां स्वायत्तीकरणम् आरब्धवती सा। अन्ते ब्रिटिश् इण्डिया नामकं साम्राज्यम् एव स्थापितं तया। अञ्जलिं बद्ध्वा शिरः अवनमय्य अस्मिन् देशे वाणिज्यार्थम् अनुमतिं प्राप्तवन्तः ते वणिजः अल्पे एव काले आश्रयदातॄणाम् एव अधिकारं स्वायत्तीकृतवन्तः। वणिजः एव राजानः अभूवन्। आगतानां तेषां शते सार्धैकशते वा वर्षेषु अतीतेषु एव तेषां विषये भारतीयानाम् असहना अत्यधिका जाता आसीत्। तस्याः एव स्फोटः सङ्घर्षरूपेण अभवत्। तस्मिन् अधिकसङ्ख्यायाः सैनिकाः एव आसन् इति कारणेन ब्रिटिश् जनाः तं सङ्घर्षं सैनिकाविद्रोहः इति निर्दिष्टवन्तः। किन्तु सः सङ्घर्षः न केवलं सैनिकैः अपि तु सर्वैः देशभक्तैः मिलित्वा कृतः आसीत्। अतः सः एव ब्रिटिश् शासनस्य विरुद्धं कृतः भारतस्य प्रथमः स्वातन्त्र्यसङ्ग्रामः इति कथनम् एव युज्यते। सायं सन्ध्यासमयः। अस्ताचलं गच्छतः सूर्यस्य किरणैः रञ्जिता आसीत् भागीरथी नदी।
तस्याः तीरे कञ्चित् 18-वर्षीयः तेजस्वी युवकः 7-वर्षीयां बालिकाम् एकां खण्डविद्यां पाठयन् अस्ति। बालिका लीलया खड्गं चालयन्ती अस्ति। नदीजले प्रतिबिम्बितैः सूर्यकिरणैः रञ्जितानि तयोः वस्त्राणि अपि सुवर्णकान्त्या शोभन्ते स्म। शताधिकाः जनाः तौ निर्निमेषम् आश्चर्येण पश्यन्तः आसन्। युवकः यदि वेगेन खड्गं चालयेत् तर्हि न तत्र आश्चर्यम्, किन्तु अल्पवयस्का काचित् बालिका खड्गं चालयति यत् तत्तु आश्चर्याय एव खलु। लीलया खड्गं चालयन्तीं बालिकां दृष्ट्वा सम्मिलिताः सर्वे जनाः आश्चर्यचकिताः सन्तः पश्यन्तः आसन्। तदा चित्तरूराज्यम् अथित्वेन आगतः झान्सीराज्यस्य राजपुरोहितः युवराजेन सह क्रीडन्ती सा बालिका का इति आत्मना सह आगतं पेश्वे बाजीरावस्य मन्त्रिणं पृष्टवान्। मोरोपन्तस्य प्रीतिपात्रं मनुबाई सा। युवराजः अपि ताम् अनुजां मन्यमानः राजोचिताः विद्याः पाठयन् अस्ति। यद्यपि सा बाला अस्ति तथापि प्रौढता अस्ति तस्याः चिन्तने। तस्याः व्यवहारः महाराज्ञ्याः इव एव अस्ति अपि इति उक्तवान् मन्त्री। राज्ञ्यां याः अर्हताः भवेयुः ताः सर्वाः तस्यां सन्ति। दर्शनेन एव मम मनसि सः विचारः आगतः अस्ति इति उक्तवान् पुरोहितः। मुगलसाम्राज्यमेव कम्पितवतः मराठानायकस्य महाराजस्य छत्रपति शिवाजेः प्रधानमन्त्रिणां वंशे जातः द्वितीयः बाजीरावः। शिवराजेः अनन्तरं तस्य प्रधानमन्त्री एव राज्यपालनम् आरब्धवान्। पश्चात् तस्य वंशजाः एव राजानः अभवन्। ईस्ट् इण्डिया संस्था वञ्चनया तेषां राज्यस्य स्वायत्तीकरणम् आरब्धवती। अन्ते केनापि अधिकारेण विना तया संस्थया दीयमानेन गौरववर्धनेन जीवनीयम् आपतितं द्वितीयबाजीरावेण। द्वितीयबाजीरावस्य पुत्राः न आसन्। स्वस्य आस्थाने उद्योगिनः कस्यचित् पुत्रस्य माधवरावनामकस्य बालकस्य बुद्धिमत्तां व्यवहारं च बाजीरावः इष्टवान्। अतः तं सः दत्तकपुत्रत्वेन स्वीकृतवान्। क्रिस्तशकं 17-अष्टादशतमे वर्षे एकस्मिन् शुभे मुहूर्ते माधवरावः बाजीरावस्य उत्तराधिकारी अभवत्। प्रवृद्धः सः एव नानासाहेब इति प्रसिद्धः अभवत्। तस्मात् खड्गविद्याम् अधीतवती तीक्ष्णमतिः साहसशीला बालिका एव अग्रे वीरवनिता झान्सीराणी लक्ष्मीबाई इति प्रसिद्धं गता। झान्सीपुरोहितः स्वराज्यं प्रतिगत्य तस्याः बालिकायाः विषयं राजानं निवेद्य तस्य अनुमतिं प्राप्य प्रधानमन्त्रिणा अन्यैः कैश्चित् प्रमुखैः सह चित्तरूनगरम् आगत्य मनुबाई झान्सीमहाराजाय गङ्गाधररावाय दातव्या इति प्रार्थितवान्। पश्चात् विवाहः अपि महता वैभवेन प्रवृत्तः। महाराज्ञी लक्ष्मीबाई अभवत्। किन्तु आनन्दमयं दाम्पत्यजीवनं तस्याः ललाटे लिखितं न आसीत्। 18 वयसि एव तया पतिवियोगः सम्प्राप्तः। अपरत्र ततः पूर्वमेव बाजीरावः अपि दिवङ्गतः। 15-17तमे वर्षे पश्चात् नानासाहेबाय गौरवधनदानं निराकृतवती ईस्ट् इण्डिया संस्था। तया कारणम् उक्तम् आसीत् यत् नानासाहेबः बाजीरावस्य औरसपुत्रः न आसीत्। तस्यां वार्तायां नानासाहेबः विश्वसितुम् एव न शक्तः।
गौरवधनस्य दानस्य अङ्गीकरणस्य अनन्तरम् एव राज्यं तस्यै संस्थायै समर्पितम् आसीत् बाजीरावेण। कथं वा तावत् शीघ्रं वचनं परिवर्तेत इति चिन्तयन् नानासाहेबः विषयं विस्तरेण ज्ञातुम् इच्छन् संस्थायै एकं पत्रं लिखितवान्। यदि भवन्तः गौरवधनं न यच्छन्ति तर्हि राज्यं पुनः अस्माकीनम् एव भविष्यति खलु। भवद्भिः एव अङ्गीकृतः नियमः भवद्भिः एव न पाल्यते चेत् सन्धेः भङ्गः जातः इत्येव मन्तव्यं खलु अस्माभिः इति। नानासाहेबस्य प्रश्नानां समुचितम् उत्तरं दातुं न शक्तवती ईस्ट् इण्डिया संस्था, अपि च तद्विषये अपेक्षाम् एव प्रदर्शितवती सा। यतः संस्थायै राज्यस्य समर्पणस्य अनन्तरं नानासाहेबस्य समीपे स्वकीयं सैन्यम् एव न आसीत्। नानासाहेबः कथमपि युद्धं कर्तुं न शक्नोति इति संस्थाजनानां विश्वासः आसीत्। भारते विद्यमानाः अधिकारिणः एवं दुर्मार्गिणः सन्ति। लण्डन् मध्ये विद्यमानाः उत्तमाः स्युः इति चिन्तयित्वा उन्नताधिकारिणे सर्वं निवेद्य आगच्छतु इति आदिश्य नानासाहेबः स्वस्य राजदूतम् अजिमुल्ला नामकम् इंग्लैंड देशं प्रति प्रेषितवान्। अजिमुल्ला विवेकी, यजमानस्य विश्वासपात्रम्, इंग्लिश फ्रेंच भाषाभिज्ञः, वाग्मी च आसीत्। लण्डन् नगरे तस्य अनेके सुहृदः अपि आसन्, किन्तु ईस्ट् इण्डिया संस्थायां तेषां कोऽपि अधिकारः न आसीत् इति कारणेन अजिमुल्ला खानः चिन्तितं कार्यं साधयितुं न शक्तवान्। तथापि विदेशवाणिज्यां सज्जनतायां नानासाहेबस्य पूर्णतया विश्वासः न नष्टः। गङ्गाधररावः मरणात् पूर्वं दत्तकपुत्रस्वीकरणाय पत्न्यै अधिकारं दत्तवान् आसीत्। पत्युः मरणं लक्ष्मीबाय्याः वज्राघातः इव एव आसीत्। तथापि दुःखं सोढ्वा पत्युः अपेक्षानुसारं भारतीयपद्धत्यानुगुणम् एकं लघुशिशुं दत्तकत्वेन स्वीकृतवती सा। दुःखम् अन्तः निरुध्य पत्युः अन्त्यक्रियाः, दत्तकस्वीकरणं च युगपत् धैर्येण निरूढवती लक्ष्मीबाई। मन्त्रिणः, अधिकारिणः, सामान्यजनाः च तस्याः असामान्यं धैर्यं, साहसं, नायकत्वगुणं, मातृहृदयं च दृष्ट्वा आश्चर्यचकिताः अभवन्। राजवंशीया काचित् विधवा दुःखसमये सहोदरादिबान्धवानां साहाय्येन विना अपि राज्यपरिपालनं करोति इति विषयः सामान्यः न खलु। राजा यदा दिवङ्गतः तदा बान्धवाः राज्यं स्वायत्तीकर्तुं प्रयत्नं कृतवन्तः एव। तथापि तान् सर्वान् निगृह्य लक्ष्मीबाई शासनव्यवहारं निर्बाधं कृतवती। अथ कदाचित् प्रधानमन्त्री चिन्ताक्रान्तः सन् लक्ष्मीबाय्याः समीपम् आगत्य, महाराज्ञी, भवत्या अधुना काचित् दुर्वार्ता श्रोतव्या अस्ति इति उक्तवान् खेदमिश्रितेन स्वरेण। पत्युः मरणवार्तातः अपि घोरतरा का वा भवितुं शक्नोति, अतः भवान् धैर्येण वक्तुम् अर्हति इति उक्तवती लक्ष्मीबाई। मातः, भवत्याः दत्तकपुत्राय राज्यं न दीयते इति वदन्ति ईस्ट् इण्डिया संस्थायाः जनाः इति उक्तवान् प्रधानमन्त्री। अस्माकं राज्यस्य उत्तराधिकारी कः भवेत् इति निर्णेतुं ते के? राज्ञः इच्छानुसारं तत् प्रचलति। राज्ञः अभावे राज्ञी एव तद्विषये निर्णयं स्वीकरिष्यति इति उक्तवती गम्भीरतया लक्ष्मीबाई। दत्तकपुत्रस्य स्वीकरणं वयं न अङ्गीकुर्मः इति ते उक्तवन्तः सन्ति इति उक्तवान् मन्त्री। तेषाम् अङ्गीकारः कैः पृष्टः अधुना? औरसपुत्रस्य इव दत्तकपुत्रस्य सर्वे अधिकाराः सन्ति एव। तच्च अस्यां भूमौ परम्परया आगतः नियमः।
एतं नियमं ये न जानन्ति, ये च भारतीयपरम्परायाः सर्वथा अजभिज्ञाः, तैः उक्तं किमर्थं वा अङ्गीकरणीयम् अस्माभिः। सीता जनकस्य पुत्री न इति कोऽपि वक्तुं शक्नोति किम्? ते तावत् अपि अजानन्तः मूर्खाः किम्? इति पृष्टवती लक्ष्मीबाई। अम्ब, ते न मूर्खाः, अपि तु परमधूर्ताः। न केवलं झान्सी, अपि तु समग्रः भारतदेशः स्वायत्तीकरणीयः इति ते योजनां कुर्वन्तः सन्ति इति उक्तवान् प्रधानमन्त्री। तत् कदापि न भवत्येव। अस्माकं मातृभूमिं विद्रोहिणां हस्ते अहं न समर्पयामि। ते यत्किमपि कुर्वन्तु नाम, अस्माभिः तु राष्ट्रस्य गौरवरक्षणार्थं स्वातन्त्र्यार्थं च कार्यं करणीयम् एव इति उक्तवती लक्ष्मीबाई। महाराज्ञ्याः तादृशानि पौरुषयुक्तानि वचनानि श्रुत्वा सर्वेषां शरीरे पौरुषस्य सञ्चारः अभवत्। तस्याः धैर्यम् अभिनन्दन्तः सर्वे तां नमस्कृतवन्तः। अनुवर्तते।